ॐ हयग्रीवाय नमः। ॐ श्रीं नमः। ॐ अम्बाय नमः। ॐ हं हयग्रीवाय नमः। ॐ ऐं महात्मने नमः। ॐ भीमात्मने नमः। ॐ श्रियश्रियै नमः। ॐ भूषणाय नमः। ॐ परोक्षये नमः। ॐ परब्रह्मणे नमः। ॐ भूर्भुवस्वराजमाय नमः। ॐ वासुते नमः। ॐ भगाय नमः। ॐ भगवते नमः। ॐ सत्यात्मने नमः। ॐ स्वाहात्मने नमः। आत्मने नमः। ॐ सौषात्मने नमः। ॐ भवात्मने नमः। ॐ वरुणात्मने नमः। ॐ विश्वात्मने नमः। ॐ विश्वात्मने नमः। ॐ ह्रीं नमः। नमः ॐ त्वरिताय नमः। ॐ रजाय नमः। ॐ खं नमः। ॐ खं नमः। ॐ गं नमः। ॐ घं नमः। ॐ नं नमः। ॐ छं नमः। ॐ जं नमः। ॐ ञं झं नमः। ॐ ञं नमः। ॐ तं नमः। ॐ ठं नमः। ॐ दं नमः। ॐ धं नमः। ॐ नं नमः। ॐ तं नमः। ॐ थं नमः। ॐ धं नमः। ॐ धं नमः। ॐ नं नमः। ॐ पं नमः। ॐ फं नमः। ॐ भं नमः। ॐ भं नमः। ॐ मं नमः। ॐ यं नमः। ॐ रं नमः। ॐ लं नमः। ॐ शं नमः। ॐ शं नमः। ॐ सं नमः। ॐ हं नमः। ॐ लं नमः। ॐ शं नमः। ॐ यमाय नमः। ॐ ॐ नमः। ॐ व्यञ्जनाय नमः। ॐ विश्वामूलीयाय नमः। ॐ अर्धविसर्गवते मधुकैटभ निर्माताय नमः। ॐ मत्तब्रह्म मदापहाय नमः। ॐ वेदो विलापवागागयाधाराय नमः। ॐ मृषार्पुदाय नमः। ॐ नारायणास्त्र निर्मात्रे नमः। ॐ मधुकैटभमर्दनाय नमः। ॐ वेदकर्त्रे नमः। ॐ वेदभर्त्रे नमः। ॐ वेदाहर्त्रे नमः। ॐ विदाम्बराय नमः। ॐ पुङ्गानुपुङ्गहेताय नमः। ॐ कवये नमः। ॐ वीरार्णवोपमाय नमः। ॐ चक्रिणे नमः। ॐ चक्रिणे नमः। ॐ गदिने नमः। ॐ खड्गिने नमः। ॐ दाग्ने नमः। ॐ निर्भयमुद्रकाय नमः। ॐ श्रीमुद्राजिनीताय नमः। ॐ हस्ततलविन्यस्तपुस्तकाय नमः। ॐ शिष्यभूतविद्यात्रीनिजवेदकाय नमः। ॐ अष्टार्णगम्याय नमः। ॐ अष्टभुजाय नमः। ॐ यष्टिषष्टिकराय नमः। ॐ पित्रे नमः। ॐ अष्टैश्वर्यप्रदाय नमः। ॐ शिष्यदत्तमूर्ति विश्रुतुताय नमः। ॐ आनीतवेदपुरुषाय नमः। ॐ विधिवेदोपदेशकृते नमः। ॐ वेदवेदान्तपुराणस्मृतिमूर्तिमते नमः। ॐ सर्वकर्मसमाराध्याय नमः। ॐ सर्ववेदमयाय नमः। ॐ विभवे नमः। ॐ सर्वार्थतत्त्वव्याख्यात्रे नमः। ॐ चतुष्षष्टिकलाधिपाय नमः। ॐ सुवैद्ये नमः। ॐ सुमुखाय नमः। ॐ शुद्धाय नमः। ॐ सुरूपाय नमः। ॐ सुखदाय नमः। ॐ सुधिये नमः। ॐ सुव्रतये नमः। ॐ संवृतये नमः। षोडशाय नमः। ॐ कालायै नमः। काल्यै नमः। ध्रुवाय नमः। धृताय नमः। ॐ प्राग्बौद्धाय नमः। ॐ देवयजनाय नमः। ॐ परिधये नमः। ॐ परिस्तराय नमः। ॐ वेदये नमः। ॐ विकरणाय नमः। द्रजाय नमः। पशवे नमः। पादाय नमः। संस्कृते नमः। ॐ विधये नमः। ॐ मन्त्राय नमः। ॐ अर्थवादाय नमः। ॐ द्रव्याय नमः। मङ्गाय नमः। ॐ दैवताय नमः। ॐ स्तोत्राय नमः। ॐ तत्राय नमः। ॐ धाम्ने नमः। ॐ गीतये नमः। ॐ उद्गीताय नमः। सर्वसाधनाय नमः। ॐ याज्ञाय नमः। ॐ विजये नमः। ॐ पुष्टये नमः। ॐ पुष्टये नमः। ॐ पुण्याय नमः। ॐ रतये नमः। ॐ भवाय नमः। ॐ सदसे नमः। ॐ सदस्य सम्पादाय नमः। ॐ प्रणनाय नमः। प्रतिपदस्थिते नमः। ॐ प्रायचित्ताय नमः। ॐ परिष्काराय नमः। ॐ धृतये नमः। निर्वहणाय नमः। ॐ बलाय नमः। ॐ नियोगाय नमः। भावनाय नमः। ॐ भाव्याय नमः। ॐ हिरण्याय नमः। ॐ दक्षिणाय नमः। ॐ मृतये नमः। ॐ आदिशे नमः। ॐ अभ्युपपत्तये नमः। ॐ तृप्तये नमः। ॐ स्वाय नमः। ॐ केवलधर्मणे नमः। ॐ अमृतकर्पणरोचकाय नमः। ॐ आचार्यस्य स्वशिष्यस्य उज्जीवनैक विशिष्टताय नमः। ॐ आहत्य योजयते नमः। ॐ दासहितैककृते जागराय नमः। ॐ ब्रह्मविद्या समास्वादचिन्ताय नमः। ॐ कृतसंस्कृतये नमः। ॐ सत्कारे सतीधात्रे नमः। ॐ शरण्यां भगवतीजाय नमः। शुभां व्याळें प्रत्यायते नमः। ॐ सर्वत्र समं समबुद्धिदाय नमः। ॐ सम्भाविताशेषदोषकृते नमः। ॐ थैर्यदात्रे नमः। ॐ मदापहाय नमः। ॐ वाचव्याख्या स्वसिद्धान्त तत्राहेतु स्वमन्त्र पाराढ्याय नमः। ॐ पञ्चरात्रप्रवर्तकाय नमः। ॐ भक्तात्मभावनाय नमः। ॐ भार्धाय नमः। ॐ अङ्गुष्ठप्रमाणवते नमः। ॐ सुदात तत्कृताकृत्यास्पदीकृत तन्मित्रारिषुयोजयते नमः। ॐ प्राणोक्रामणाय नमः। विश्वसेनास्तिकाय नमः। ॐ तेन दिव्यपञ्चे प्रमामयित्रे नमः। ॐ भास्वरासन पर्यङ्कप्रापकाय नमः। ॐ पशेकविद्या संसिद्धि संसिद्ध सर्ववैभवाय नमः। ॐ श्रीकान्तस्वात्मदर्शकाय नमः। ॐ देशदैकरचर्यात्मदेव प्रणामनाय नमः। ॐ। अनन्ताक्षिसाहस्र सादरालोकपात्र प्रापकाय नमः। मम कुमार युवाकार श्रीकान्त प्रणामैत्रे नमः। ॐ अनविच्छिन्नानन्त कारितगिरिजिताय नमः। ॐ दासकृत असङ्ख्य प्रणमनोत्थान प्रसन्नहृदय नमः। ॐ श्रीसहित स्वप्रारब्ध जीवपुत्र प्रकर्षकाय नमः। ॐ भव्याय नमः, विष्णुस्थानाय नमः, सनातनाय नमः, ॐ नित्यानुभवाय नमः, ॐ नेदीयते नमः, दवीयते नमः, ॐ दुर्विभावनाय नमः, सनत्कुमाराय नमः, दात्रे नमः, सुगन्धये नमः, ॐ सुखदर्शनाय नमः, ॐ तीर्थाय नमः, तितिक्षवे नमः, तीर्थाङ्ग्रिये नमः, ॐ तीर्थपादुकाय नमः, ॐ सुतये नमः, तीर्थवसुदीक्षितये नमः, ॐ विघ्नतेजसे नमः, तीव्राय नमः, नामयाय नमः, ॐ ईशादिवृषद्वेद्याय नमः, मन्त्रोपनिषत् आत्मकाय नमः, ईचे नमः, ॐ अन्तस्थाय नमः, दूरस्थाय नमः, कल्याणतम रूपवते नमः, ॐ प्राणानां प्राणनाय नमः, ॐ पूर्णज्ञानरवि सद्योग्ये नमः, ॐ सान्निध्योपासि वीक्षिताय नमः, ॐ संवर्गविद्यावेद्यात्मने नमः, ॐ परषोडशकलाय नमः, ॐ उपभोगविद्येभ्याय नमः, पञ्चाज्ञानशरीरकाय नमः, वैश्वानराय नमः, ॐ महाविष्णवे नमः, केशवाय नमः, मधुसूदनाय नमः, गोविन्दाय नमः, पुण्डरीकाक्षाय नमः, विष्णवे नमः, विश्वम्भराय नमः, हरये नमः, आदित्याय नमः, सर्ववागीशाय नमः, सर्वाधाराय नमः, सनातनाय नमः, निराधाराय नमः, निराकाराय नमः, गिरीशाय नमः, निरुपद्रवाय नमः, निरञ्जनाय नमः, निष्कलङ्काय नमः, नित्यतृप्ताय नमः, दायकाय नमः, श्रीमते नमः, लोकत्रयाधीशाय नमः, शिवाय नमः, सारस्वतप्रदाय नमः, वेदोद्धत्रे नमः, वेदनिधये नमः, वेदरूपाय नमः, विश्वगोत्रे नमः, विधिस्तुताय नमः, विजेन्द्र शिव श्री लक्ष्मी हयवदन परब्रह्मणे नमः। आधारं सर्वविद्यानां हयग्रीवमुपास्महे। ॐ वागीश्वराय विद्महे हयग्रीवाय धीमहि तन्नो प्रचोदयात्। ॐ वागीश्वराय विद्महे हयग्रीवाय धीमहि तन्नो प्रचोदयात्। विशुद्धविज्ञानगणस्वरूपं विज्ञानविश्वासं ध्यानेन्द्रं देवहैग्रीवं शरण्ये। प्राप्तिरस्तु। ஓ சரி சரி. சத்விஷ்ணு. ो।